नमस्ते मित्रों, श्रावण सुद पूर्णिमा ने भारत सरकारे संस्कृत दिवस तरीके जाहिर कर्यो छे। त्यारे संपूर्ण भारतवर्ष में विविध संस्थाओं, विविध गुरुकुळों, विविध पाठशालाओं, विविध शालाओं, विविध कॉलेजों संस्कृत दिवस तरीके उजवी रही छे। तो आजे आपणे आ संस्कृत दिवस ने अनुलक्षीने श्री सोमनाथ संस्कृत विश्वविद्यालयना प्राध्यापक दीपेश भाई विनोद भाई कत्तीरा जोड़े एक विशेष मुलाकात लईशु। तो चालो मळीए आपणे दीपेश भाई विनोद भाई कत्तीरा ने। जी दीपेश भाई, आपनो स्वागत छे। धन्यवाद नील भाई जी। आजे संपूर्ण भारतवर्ष संस्कृत दिवस ने उजवी रह्यो छे, त्यारे मने एवुं लागे छे કે સંસ્કૃત ભાષા ખૂબ કઠિન છે, તો શું સંસ્કૃત ભાષા કઠિન છે? મહોદય, સંસ્કૃત ભાષા વસ્તુતઃ અતીવ સરળા અસ્તિ, યથા ગુજરાતી ભાષા, યથા મરાઠી ભાષા, તથૈવ સંસ્કૃત ભાષા અતીવ સરળા અસ્તિ। હા, મેઘદૂતે શાકુંતલે તુ સાહિત્યિકી ભાષા અસ્તિ। સાહિત્યિકી ભાષા સદૈવ શિષ્ટા ભવતિ, કઠિના ભવતિ, किन्तु यस्याः भाषायाः वयं व्यवहारे प्रयोगं कुर्मः सा भाषा तु अतीव सरला अस्ति। यथा इदानीम् अहं वदामि, भवान् सहजतया मम भाषणं ज्ञातुं शक्नोति खलु? साची वात छे साहेब, मने आम संस्कृत आवडतु न हतु, परन्तु तमे अत्यारे जे बोल्या ए बधुं ज मने समजायुं। तमारी वात एकदम साची छे, परन्तु साहेब मने एक प्रश्न छे કે સંસ્કૃત ભાષા તમારા બધા વિદ્યાર્થીઓ છે કે એ પરંપરામાં આવે છે, તો એના માટે તો સંસ્કૃત ભાષા યોગ્ય છે, તો શું બીજા બધા માટે પણ સંસ્કૃત ભાષા એવી જ રીતે ઉપયોગી છે ખરી? આમ અવશ્ય, સંસ્કૃત ભાષા તથા ચ ભાષયા લિખિતમ રામાયણમ મહાભારતમ ઉપનિષદઃ ઇત્યાદિ સાહિત્યમ કેવલમ એતાદૃશ પારંપરિક વિશ્વવિદ્યાલયેષુ पंडितानां विद्वत्पूर्ण विद्वत्चर्चार्थं नास्ति, किन्तु एतत् सर्वं साहित्यं तत्र लिखिताः विचाराः वस्तुतः सामान्यजनाः ये समाजे निवसन्ति तेषाम् उपकाराय अस्ति। अतः यावत्पर्यन्तं सामान्याः जनाः एतत् सर्वं साहित्यं न पठिष्यन्ति, तावत् एतस्य साहित्यस्य अपि सार्थकता नास्ति। अतः सर्वेपि अवश्यं संस्कृतं पठित्वा एतत् सर्वमपि साहित्यं पठन्तु इति मम अद्य अभ्यर्थना अस्ति। तो आपनो कहेवुं एम छे के बधा संस्कृत भाषा बोली सके, तो शुं हुं एक रिपोर्टर तरीके हुं पण संस्कृत भाषामां व्यवहार करी शकुं? मानी लो के कोई डॉक्टर होय तो ए पण शुं एना दर्दी जोड़े संस्कृत भाषामां व्यवहार करी शके? શું કોઈ વેપારી એના ગ્રાહક જોડે સંસ્કૃત ભાષામાં વ્યવહાર કરી શકે? અને કરી શકે તો એ કયું માધ્યમ છે કે જેના કારણે એ આવી રીતે પણ વ્યવહાર કરી શકે? હા મહોદય, ભવતા પ્રશ્નઃ બહુ ઉત્તમઃ। કિં સંસ્કૃત ભાષયા વ્યવહારઃ શક્યતે? તર્હિ એતસ્ય ઉત્તરમસ્તિ આમ, સંસ્કૃત ભાષયા સર્વે જનાઃ સરળતયા વ્યવહારં કર્તું શક્નુવંતિ। ભારતે પ્રાચીનકાલે સર્વત્ર जनाः संस्कृतेनैव व्यवहारं कुर्वन्ति स्म। इदानीमपि भारतवर्षे केचन ग्रामाः सन्ति, केचन कुटुम्बाः सन्ति, यत्र अविरतं निरन्तरं संस्कृतेन व्यवहारः भवति। वस्तुतः वयं यदा गुजरातीभाषां वदामः तर्हि गुजरातीभाषायां ये शब्दाः सन्ति तेषु अनेके शब्दाः संस्कृतभाषातः एव आगताः। अतः भवान् तान् शब्दान् तु जानाति एव, केनचित् प्रयत्नेन भवानपि यथा अहम् इदानीं संस्कृतेन वदामि तथा भवानपि वक्तुं शक्नोति, वणिजः अपि वक्तुं शक्नुवन्ति, अधिवक्तारः अपि वक्तुं शक्नोति। जी साहेब, खूब खूब धन्यवाद। सांभळ्युं छे के आ संस्कृत दिवसनी जोड़े आ आखू सप्ताह संस्कृत सप्ताह महोत्सव तरीके उजवाई रह्युं छे, तो साहेब अमारी आ चेनलना माध्यमथी બધા લોકોને અમારે વિશેષ સંદેશ આપવો હોય તો આપના માધ્યમથી અમે અમારા પ્રેક્ષકોને સંદેશ આપવા માંગીએ છીએ, તો આપના દ્વારા કંઈ આ સંસ્કૃત સપ્તાહને લઈને વિશેષ સંદેશ હોય તો આપ કૃપયા અર્પણ કરશો? અવશ્ય, ભવંતઃ એકમ વિષયમ જાનીયુઃ, સંસ્કૃતમ કીદૃશમ પ્રયોક્તવ્યમ,
कीदृश संस्कृतेन व्यवहारः करणीयः इत्यस्य विषये भारत सर्वकार द्वारा एकः आलेखः स्वीकृतः अस्ति। सः आलेखः इत्युक्ते सरल मानक संस्कृत मानकम् इत्युक्ते स्टैंडर्ड। इदानीं नूतन शिक्षानीतौ अपि सरल मानक संस्कृतस्य उल्लेखः अस्ति। एवञ्च भारत सर्वकारस्य एतादृश दृष्टिः अस्ति यत् अग्रे गत्वा सरल मानक संस्कृतेन सर्वत्र व्यवहारः भवेत्। मानकम् इत्युक्ते अस्माकं ऋषिभिः स्थापिताः नियमाः एव मानकं सन्ति। एवञ्च तान् नियमान् आश्रित्य संस्कृतभाषायाः सरलस्वरूपेण अपि व्यवहारः शक्यः अस्ति। सः एव व्यवहारः अस्माभिः कर्तव्यः। सः एव सरलं मानकं संस्कृतम् इति उच्यते। तर्हि मित्राणि आगच्छन्तु, वयं सर्वे प्रयत्नं कुर्मः एवञ्च सरलेन मानकेन संस्कृतेन व्यवहारं कुर्मः। खूब खूब आभार साहेब। तो मित्रों, आज संस्कृत दिवस अने संस्कृत सप्ताह महोत्सव ना विशेष रिपोर्ट साथे कैमरामैन कपिल भाई जोड़े दवे नील रिपोर्टर हूँ, आप सबनों खूब खूब आभार मानू छू। धन्यवाद।